न स्वर्गं तुलयामलवेनापि न स्वर्गं न पुनर्भवम् भगवत् संगी संगस्य मर्त्यानां किमुत आशिषः इति उच्यते। अत्र बहु लिखितं वर्तते। अत्र सम्यक् स्वरूप अभिव्यक्तिः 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 अभावः जननस्य च अप्रयत्नात् ततो वृद्धि हेतु सत्संगतिर्वरा इति वायुप्रोक्ते। अत्र एवमुच्यते दीर्घकालीन सत्रकरणमन्तरेण अल्पकालीन यज्ञकरणेन अंतःकरणस्य शुद्धिः भवति। एवञ्च शुद्धान्तःकरणजन्यज्ञानात् मोक्षः सुकरः। इदानीं भवद्भिः सत्रम् आचर्यते। एतत् सत्रं कियत्पर्यन्तम्? अत्र किमुच्यते भागवते? 1,000,000 वर्षपर्यन्तम् इति उच्यते। परन्तु 1,000,000 वर्षपर्यन्तं सत्रस्य आचरणेन कालः व्यतीतो भवति। अस्माकम् अंतःकरणशुद्धिः आवश्यकी वर्तते। अंतःकरणशुद्ध्यर्थं दीर्घसत्र आचरणात् अल्पकालीन सत्रस्य यागस्य यज्ञस्य वा आचरणेन अस्माकम् अंतःकरणं शुद्धं भवति। अनन्तरम् अस्माभिः ज्ञानं प्राप्तुं शक्यते। अतः शुद्धान्तःकरणेन ज्ञानम् उपलभ्यते, ज्ञानेन मोक्षः भवति। अतः एतावत्पर्यन्तं बहु दीर्घकालपर्यन्तं सत्रस्य आचरणे कः लाभः? कुतो वा एवम् आचर्यते 1,000,000 वर्षपर्यन्तम् इति प्रश्नः, समीचीनप्रश्नः। परन्तु उत्तरमपि तथैव वर्तते। भगवान् वेदव्यासः वदति तुलयामलवेनापि न स्वर्गं न पुनर्भवम् भगवत्सङ्गिसङ्गस्य मर्त्यानां किमुत आशिषः इति उक्तम्। भगवत्सङ्गिनः के? वैष्णवाः, विष्णुभक्ताः। भगवत्सङ्गे ये वर्तन्ते, संबंधे ये वर्तन्ते ते भगवत्सङ्गिनः। के? विष्णुभक्ताः, भगवद्भक्ताः। तेषां भगवत्सङ्गिनां सङ्गः, तेषां सम्बन्धः, तेषां सेवादिकरणं, सेवालक्षणस्य सकाशात् यत् सुखम् उपलभ्यते, अर्थात् 1,000,000 वर्षपर्यन्तं यदि यज्ञः आचर्यते, सत्रम् आचर्यते, तर्हि अस्मिन् सत्रे भगवतः विष्णोः आराधनं क्रियते। अनन्तरं श्रीमद्भागवतादिप्रवचनादिकं भवति। अत्र ज्ञानिनः समागच्छन्ति, भगवत्सङ्गिनः समागच्छन्ति, तेषां सङ्गः अस्माकं भवति, तेषां सम्बन्धः अस्माकं भवति। अल्पकालीन यज्ञः यद्याचर्यते, यज्ञस्य समाप्त्यनन्तरं सर्वे विष्णुभक्ताः स्वस्वग्रामं प्रति गमिष्यन्ति। तदानीं किं भवति? अस्माकम् अल्पकाले एव भगवत्सङ्गिनां विष्णुभक्तानां सम्बन्धः जायते। अतः तथा न भवेत्। बहुकालवर्षपर्यन्तम् अस्माकं भगवद्भक्तानां वैष्णवानां विष्णुभक्तानां सहवासः भवेत्, सम्बन्धः भवेत्, सङ्गः भवेत् इति दृष्ट्या
अस्माभिः दीर्घकालीन सत्रम् अस्माभिः आयोजितं वर्तते इति उच्यते अत्र। अतः दीर्घकालीन सत्रस्य कारणं किम् इति चेत् बहुकालीन सत्रस्य आचरणेन सर्वे सज्जनाः बहुकालपर्यन्तम् अत्रैव सत्रे निवसन्ति, परस्परं सम्भाषणं कर्तुं शक्यते, तत्त्वविचारः अत्र प्रवर्तते, भगवत्कथाः श्रूयन्ते, कथयन्ति, आस्वादयन्ति च। अतः अयं सङ्गः नष्टो भवति यदा सत्रम् अल्पकालीनं भवति। अतः बहुकालीनं सत्रं भवेत्, सज्जनानां मेलनम् अस्माकम् उपलभ्यते, तदेव अस्मिन् श्लोके उच्यते। भगवत्सङ्गिसङ्गस्य, भगवत्सङ्गिनां विष्णुभक्तानां सङ्गस्य लवेनापि लवेनापि लवलक्षणकालावच्छिन्नभागेनापि अर्थात् अत्यन्त अल्पभागेनापि सः स्वर्गं दुःख असंभिन्नप्रदेशे नाकलक्षणं स्वर्गं वा अथवा अपुनर्भवं कैवल्यं सम्यक् स्वरूपाभिव्यक्त जनन अभावलक्षणं न तुलयामः, तुलयितुं न प्रभवामः। अर्थात् मोक्षमपि स्वर्गमपि न तुलयामः वयं, ततोपि अधिकतरेण आनन्दः अस्माकं सज्जनानां सहवासे भवति। अतः दीर्घकालीन सत्रम् आवश्यकम् इति उच्यते। यदि वयं स्वर्गं प्रदास्यामः शीघ्रमागच्छन्तु इति आह्वानं। कुत्र आह्वानं? यत्र सत्रं प्रवर्तते, सज्जनाः तत्र मिलिताः सन्ति, तद्विहाय स्वर्गं प्रति आगन्तुम् इच्छवः वर्तन्ते, जिगमिषः वर्तन्ते, कृपया आगच्छन्तु इति यदि देवाः आह्वयन्ति तर्हि न गन्तव्यं, यतः स्वर्गादपि अधिकं सुखं भगवत्सङ्गिसङ्गस्य उपलभ्यते। अतः भगवत्सङ्गिसङ्गस्य लवेनापि स्वर्गं वा अपुनर्भवं मोक्षं वा न तुलयामः इति उक्तम्। भगवत्सङ्गिसङ्गस्य लवेनापि न स्वर्गं न पुनर्भवं तुलयामः, न तुलयामः, मर्त्यानां किमुत आशिषः, तदेव उच्यते। अतः मर्त्यानां मर्त्यशरीर भोग्यराज्यादिसम्पदः किम्? अतः मर्त्यानां किं मर्त्यशरीर सम्बद्ध सुखानां विषये किं वक्तव्यं? न तुलयामः इत्येव वक्तव्यम्। सायुज्यादिविशिष्टफलहेतुत्वेन अन्तरङ्गत्वात् न समः इत्यर्थः। अर्थात् भगवत्सङ्गेन किं भवति अस्माकम् इति चेत् सायुज्यरूपमोक्षप्राप्तिः भवति। अतः भगवत्सङ्गः आवश्यकः इति अत्र उच्यते। क्षिप्रमुक्तौ तदनन्तरं पूर्वस्मात् अतिरिक्तफलविशेषाभावात् चिरसमयसञ्चीर्ण महत्सेवादिलक्षणसङ्गस्य अतिसुखहेतुत्वेन तस्य च इह दीर्घसत्रकरणव्याजेन सम्भवात् इदमेव सर्वैः अनुष्ठातव्यम् इत्युक्तम् अनेन। अतः दीर्घसत्रकरणेन अस्माकं बहुकालपर्यन्तं सज्जनानां सहवासो भवति। तेन अस्माकम् अत्यन्तं सुखम् अर्थात् सायुज्यं, सामीप्यं, सालोक्यं, साष्टिता इति मोक्षेऽपि चत्वारः वेदाः सन्ति। तत्र सायुज्यमोक्षः एव उपलभ्यते केषां बहुकालपर्यन्तं भगवत्सङ्गसङ्गिनाम्। अतः भगवत्सङ्गिसङ्गस्य
लवेनापि अल्पेनापि स्वर्गस्य वा इतरमोक्षस्य वा साम्यं नास्ति इति उक्तम् अत्र। अतः अस्माभिः दीर्घकालपर्यन्तं सत्रं समाचर्यते इति उच्यते। तदेव उक्तम्। अत्र सम्यक् स्वरूपाभिव्यक्तिः अभावः जननस्य च अप्रयत्नात् ततो वृद्धिहेतोस्तत्संग संगतिर्वरा इति वायुप्रोक्ते। एवम् अपुनर्भवम् इति कुतः उक्तम् इति अत्र प्रश्नः। अपुनर्भवं नाम किं? पुनर्भवः न भवति, अर्थात् संसारे पुनरुत्पत्तिः न भवति। कदा? यदा मोक्षं गच्छामः तर्हि अस्माकं पुनरुत्पत्तिः नास्ति। एवञ्च मोक्षादपि सत्सङ्गः वरम् इति अत्र उच्यते किल इति चेत् तथा न। सम्यक् स्वरूपाभिव्यक्तिः यस्मिन् मोक्षे सम्यक् स्वरूपाभिव्यक्तिः न भवति तादृशमोक्षापेक्षया भगवत्सङ्गिसङ्गः वरम् इति तथा उक्तम् इति ज्ञातव्यम्। मोक्षादपि आधिक्यं नाम तथैव, अर्थात् सायुज्यमोक्षमेव भगवत्सङ्गिसङ्गस्य पुरुषस्य उपलभ्यते। सम्यक् अस्माकं आनन्दस्य स्वरूपाभिव्यक्तिः यत्र न भवति तादृशमोक्षेन मोक्षादपि भगवत्सङ्गिसङ्गः अत्यन्तं वरम् इति उच्यते अत्र। को नाम तृप्येत् रसवित्कथायां महत्तमैकान्तपरायणस्य नान्तं गुणानाम् अगुणस्य जग्मुः योगेश्वरा ये भवपाद्ममुख्याः इति उच्यते। तदेव उच्यते अत्र। किमुच्यते अत्र? को नाम तृप्येत् रसवित्कथायां, तदेव उच्यते। भगवत्कथा यत्र प्रवर्तते, भागवतादिकथाः यत्र प्रवर्तन्ते तस्मिन् स्थले सज्जनानां सहवासः अस्माकं भवति। आध्यात्मिकविषयचर्चाः तत्र भवन्ति। विशेषरूपेण तत्त्वज्ञानम् उपलभ्यते। भगवत्कथाश्रवणेन आनन्दः उपलभ्यते। तदेव उच्यते को नाम तृप्येत् रसवित्कथायाम्। अल्पकालेनैव तत् कर्तुं शक्यते किल इति चेत् नैव। को नाम तृप्येत् रसवित्कथायां, रसवित्कथा या वर्तते, रसस्यन्दिनी या कथा वर्तते, भागवती कथा या वर्तते, तादृशकथायां श्रवणे यः मनुष्यः रतो वर्तते सः कथम् अल्पकालेन तृप्येत्। अल्पकालं यदि शृणोति भागवत्कथादिकं नैव एतावता नालं पुनः वक्तव्यं बहुकालपर्यन्तं भवेत् इयं कथा इत्येव ते प्रार्थयन्ति। तदेव के तथा प्रार्थयन्ति इति चेत् महत्तमैकान्तपरायणस्य, महत्तम एकान्तपरायणस्य के ये भवपाद्ममुख्याः, भवः शिवः, पाद्मः ब्रह्म, ये तन्मुख्याः भवः शिवः पाद्मः ब्रह्म तौ मुख्यौ येषान्ते भवपाद्ममुख्याः अन्ये देवाः योगेश्वराः तत्त्वदधिकारी योग्य मोक्ष उपाय उपदेष्टृप्रदानाः ते अगुणस्य, अगुणस्य इत्यस्य अर्थः कः? गुणरहितः, सत्त्वगुण रजोगुण तमोगुणरहितस्य इत्यर्थः। सत्त्वादिगुणरहितस्य सर्वकार्येषु प्रधानस्य वा अगुणस्य इत्यस्य गुणः नाम अमुख्यः, अगुणः नाम प्रधानः। सर्वकार्येषु मुख्यस्य प्रधानस्य वा यस्य ज्ञानादिगुणानाम् अन्तम् अवसानं न जग्मुः, तदेव उच्यते। न जग्मुः ये योगेश्वराः नान्तं जग्मुः,
नान्तं गुणानां ज्ञानादिगुणानाम् अन्तं न जग्मुः ज्ञानादिगुणानां अंतम अवसानं न जग्मुः पूर्णरूपेण भगवद्गुणानां ज्ञानं न भवति अतः बहुकालपर्यन्तं ब्रह्मादयः देवाः अपि भगवत्कथायां रताः सन्ति अतः सर्वदा भगवत्कथायां रतिर्भवेत् को नाम पुमान् तस्य मुक्तामुक्तब्रह्मादीनां महत्तमानाम् एकान्ततः नियमेन परायणस्य उत्तमाश्रयस्य अथवा महत्तमेभ्यः एकान्ततः परायाः उत्कृष्टायाः श्रियोऽपि लक्ष्म्याः अपि अयनस्य वा हरेः कथायां तृप्येत् महत्तमैक कान्तपरायणस्य परायणस्य परा अर्थात् परायाः उत्कृष्टायाः लक्ष्म्याः अपि अयनस्य हरेः इत्यर्थः परायणस्य हरेः कथायाम् इति तत्रापि अन्वयं कर्तुं शक्यते तत्र अन्य कथायां तृप्येत् अलम बुद्धिं प्राप्नुयात् इत्यर्थः कोऽपि पुरुषः श्रीमद्भागवत कथादि श्रवणानन्तरं तृप्तिं न गच्छति इति अत्र तात्पर्यं वर्तते कीदृशः पुरुषः रसवित् सारज्ञानी स्वादु विद्वान् इत्यर्थः तदेव वर्तते रसवित् कः पुरुषः इति रसवित् रसज्ञानी इत्यर्थः रसज्ञानी इत्यस्य अर्थः कः सारज्ञानी सारज्ञानी नाम सारात् सारतरो हरिः अतः हरिविषयकज्ञानं यस्य वर्तते तादृशपुरुषः सारज्ञानी स्वादु विद्वान् कथायाम् अलम बुद्धिं कथं प्राप्नुयात् सः कथं तृप्येत् कथं प्राप्नुयात् नैव तृप्तिं गच्छति अतः बहुकालसत्रं बहुकालीनं यत् सत्रं वर्तते तदेव वरं भवति तत्र भगवत्कथा प्रवर्तते अनन्तरं भगवद्विचाराः प्रवर्तन्ते ज्ञानिनां सेवनं कर्तुं सेवां कर्तुम् अवकाशः उपलभ्यते अतः बहुकालपर्यन्तं भगवत्कथा भागवती कथा भवेत् प्रवर्तेत इति अत्र उच्यते को नाम तृप्येत् रसवित्कथायां महत्तमैकान्तपरायणस्य नान्तं गुणानाम् अगुणस्य जग्मुः योगेश्वराये भवपाद्ममुख्यः ततो भवान् वै भगवत्प्रदानो महत्तमैकान्तपरायणस्य हरेरुदारं चरितं विशुद्धं शुश्रूषतां नो विदनोतु विद्वन् इति पुनः तदानीं तत्र प्रार्थना अपि क्रियते हरये नमः श्रीकृष्णार्पणमस्तु हरये नमः आचार्य इदानीं पूजा वर्तते शीघ्रं धन्यवादः आचार्य धन्यवादः